वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं डॉक्टर एस.टी.के. श्रीरंगाचार्युलु आन्ध्रदेशे राजमहेन्द्रनगरे संस्कृतकलाशालायाः अध्यक्षपदवीं निरूह्य इदानीं निवृत्तोऽस्मि। अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य भट्टोजीदीक्षितकर्तृकस्य वैयाकरणमतोन्मज्जन नामक कारिकाग्रन्थस्य व्याख्यानभूते भूषणसारग्रन्थे कतिचन मुख्यांशाः प्रस्तौमि। फलव्यापारयोः विशेषणविशेष्यभावः एवं आख्यातार्थकारस्य मयप्रकारः प्रकृतिप्रत्यार्थयोः प्रत्यार्थस्य प्राधान्यमिति न्यायस्य विवरणं भावप्रधानमाख्यातमिति निरुक्तकारवचनस्य विवरणं पश्चिमगोधावती इति तिङन्तद्धैगतवाक्ये बोधप्रकारः इत्येते विषयाः अत्र वर्तन्ते। प्रथमतः फलव्यापारयोरुभयोरपि विशेषणत्वं विशेष्यत्वं च इति वैयाकरणसिद्धान्तः। पचति गच्छति एधते इत्यादौ फलव्यापारौ उभावपि धात्वर्थौ। तयोर्मध्ये कस्य वा विशेष्यत्वं नाम प्राधान्यं, कस्य विशेषणत्वम् इति शङ्कायाम् उभयोरपि विशेषणत्वं विशेष्यत्वं च। कथमिति चेत् चैत्रः तण्डुलं पचति, रामः वनं गच्छति इत्यादि वाक्यानाम् अर्थबोधः पदार्थबोधं विना न सम्भवति। अतः प्रथमतः पदार्थबोधः, ततः वाक्यार्थबोधः सञ्जायते। वाक्यार्थश्च पदार्थानां परस्परविशेषणविशेष्यभावरूपं तथा च विशेष्यनिष्ठौ इतरपदार्थनिष्ठविशेषणतानिरूपितविशेष्यत्वं च वाक्यार्थ इति फलति। यथा राज्ञपुरुषः गच्छति, अस्मिन् वाक्ये राजादिनिष्ठप्रकारतानिरूपितपुरुषनिष्ठविशेष्यत्वं वाक्यार्थः। तस्मात् चैत्रः तण्डुलं पचति इत्यादावपि वाक्यार्थः परस्परविशेषणविशेष्यभावापन्न एव। पचति गच्छति इत्यादि तिङन्तेषु फलं विकृत्यादि, कर्तृनिष्ठभूत्कारादिः व्यापारः। एवं स्थिते कर्तृप्रत्ययसमव्याहारे नाम चैत्रस्तण्डुलं पचति इत्यत्र चैत्रनिष्ठः तण्डुलकर्मकः विकृत्यनुकूलो व्यापारः इति फलापेक्षया व्यापारस्य प्राधान्यात् तत्र फलं विशेषणं व्यापारस्तु विशेष्यम्। अतः फलनिरूपितप्राधान्यवान् व्यापारः इति वाक्यार्थः सम्पन्नः। पचते तण्डुलश्चैत्रेण इति कर्मतिङन्तेऽपि चैत्रकर्तृकः तण्डुलाश्रयः विकृत्यनुकूलो व्यापारः इति व्यापारस्य विशेष्यत्वमेव। कर्मकृत्समव्याहारे पक्वस्तण्डुल इत्यादौ व्यापारजन्य विकृत्याश्रयाभिन्नस्तण्डुलः इति बोधोदयात् फलस्यैव प्राधान्यमिति तस्यैव विशेष्यत्वम्। अत एव फलव्यापारयोः धातुरिति प्रथमश्लोके फले प्रधानं व्यापारः इति फलनिरूपितप्रधानवान् व्यापारः इत्येको अर्थः।
अत्र व्यापारस्य विशेष्यत्वं फलस्य तु विशेषणत्वमेव फलस्य विशेष्यत्वमिति तन्त्रिण उभयार्थः तस्मात् फलव्यापारयोरुभयोरपि विशेष्यत्वं विशेषणत्वं च न कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण कर्तृकर्मणोः देकयोर्द्विवचनेकवचने इति सूत्रेण एवं बहुषु बहुवचनम् इति सूत्रेण च तथा वर्तमाने लटु परोक्षे लटु अनद्यतने लुटु इत्यादि सूत्रैश्च कर्तृकर्मसङ्ख्याकाराणां सूत्रकारेण भगवता पाणिनिमहर्षिणा उपदिष्टम् तत्र कर्तरिलकारे कर्ता निष्ठत्वसम्बन्धेन धात्वर्थव्यापारे अन्वेति कर्मप्रत्यये चैत्रेण पच्यते तण्डुलः इत्यादौ कर्म धात्वर्थबले निष्ठत्वसम्बन्धेन विशेषणम् एवम् आख्यातार्थकर्तृकर्मणोः प्रकृत्यर्थे धात्वर्थे विशेषणतया अन्वेति संख्या तु कर्तृप्रत्यये आख्यातार्थकर्तृविशेषणतया अन्वेति कर्मप्रत्ययेपि आख्यातार्थकर्मणि विशेषणतया एव अन्वेति यद्यपि कर्तृकर्मणोरिव प्रकृत्यर्थे धात्वर्थे अन्वेतुं शक्यते तथापि समानप्रत्ययोपात्तत्वात् इति न्यायेन तथा अन्वेतुं शक्यते इति युक्तम् अतः धात्वर्थापेक्षया प्रत्यासत्यतिशयसत्वात् प्रत्ययार्धे धर्मिण्येव नाम प्रत्ययार्धकर्तरि प्रत्ययार्धकर्मणि च प्रत्ययार्धसंख्यायाः अन्वयो युक्तः तथा च समवायसम्बन्धेन आख्यातार्थसंख्याप्रकारकबोधं प्रति आख्यातजन्यकर्तृविषयक उपस्थितिः कारणम् इत्येवं कार्यकारणभावः भवति एवं समवायसम्बन्धेन आख्यातार्थसंख्याप्रकारकबोधं प्रति आख्यातजन्यकर्मोपस्थितिः कारणम् इति कार्यकारणभावः व्यापारपदेन आत्मनिष्ठः कृतिरूपः यत्नः शरीरनिष्ठः भूत्कारादिश्च व्यापारः ग्राह्यः इति नैयायिकानाम् आशयः तदुक्तरीत्या कृतिरूपयत्नः शरीरनिष्ठभूत्कारादिः इत्येवं व्यापारद्वयं स्वीक्रियते तैः तद्वत्येव पचीति इत्यादि व्यवहारात् अतः आख्यातस्य कृतौ शक्तिः कृतित्वं तु जातिरूपं शक्यतावच्छेदकं समानप्रत्ययोपात्तत्वेपि आख्यातार्थसंख्यायाः प्रथमान्तार्धे एव अन्वयः वक्तव्यः यतो हि चैत्रस्तण्डुलं पचति इति कर्तराख्याते आख्यातार्थसंख्यायाः प्रथमान्तार्धे आश्रियतासम्बन्धेन अन्वयः प्रथमान्तार्धे कर्माख्याते चैत्रेण तण्डुलः पचते इत्यादावपि आख्यातार्थसंख्यायाः प्रथमान्तार्धे तण्डुले आश्रियतासम्बन्धेन अन्वयः युक्तः तथा च आख्यातार्थसंख्याप्रकारकबोधे प्रथमान्तपदजन्योपस्थिति हेतुरिति कार्यकारणभावः स्वीकर्तव्यः इति परन्तु नैयायिकोक्तस्य कार्यकारणभावस्य चन्द्रैव मुखं दृश्यते इत्यादौ अव्याप्तिरूपदोषः प्रसज्यते यतो हि तस्मिन् चन्द्र इति प्रथमान्तपदम् तत्र आख्यातार्थसंख्यायाः मुखे इव चन्द्रेपि अन्वयः वक्तव्यः तस्यापि प्रथमान्तोपस्थापितत्वात् एवं देवदत्तः भुक्त्वा व्रजति इत्यादौ देवदत्तार्थे इव भुक्त्वेति क्त्वाप्रत्ययान्तार्थेपि प्रथमान्तार्थस्य अन्वयः प्रसज्यते
भुक्त्वा इत्यत्र भुजधातोः समानकर्तृकयोः पूर्वकाले इति सूत्रेण क्त्वा प्रत्यये तस्मात् सुप्रत्यये त्वान्तस्य त्वातो सुनकुसुनः इति सूत्रेण अव्ययसंज्ञायाम् अव्ययादाप्सुपः इति सूत्रेण सुपः लुकि तस्य प्रत्ययरक्षणेन पुनः सुबन्धत्वम् आयाति। एवं देवदत्त इतिवत् भुक्त्वेति च प्रथमान्तपदमपि आख्यातार्थसङ्ख्यायाः नयापत्तिः तद्दोषवारणा एव अन्य अविशेषणे भूतेति विशेषणं प्रथमान्तपदयोऽवस्थितिरित्यत्र देयम् इति गौरवञ्च आपद्यते नैयायिकमते। तथा कृतेपि त्वाप्रत्यान्तार्थस्य वर्जनक्रियायाम् उत्तरकालिकत्वसंसर्गेण विशेषतया न तत्र आख्यातार्थसंख्यापतिरूपो दोषः वर्तते इति तैः उक्तं। तथापि सम्बुध्यन्ते दोषः प्रसज्यते। हे चैत्र मैत्रो ग्रामं गच्छति इति वाक्ये आख्यातार्थसंख्यायाः प्रथमासम्बुध्यन्तार्थेऽपि अन्वयापत्तिः तदर्थं पुनः सम्बुध्यन्तभिन्नस्य इति विशेषणं देयम्। एवं रीत्या विशेषणप्रदाने भावस्य कार्यकारणभावस्य अनवस्थापत्तिः अतिगौरवञ्च नैयायिकमते आपद्यते। अतः आख्यातार्थसंख्यायाः प्रथमान्तार्थे अन्वयः अयुक्त एव। तस्मात् आख्यातार्थसंख्यायाः कर्तृप्रत्यये कर्तरि कर्मप्रत्यये कर्मणि च अन्वयः न्याय्य एव समानप्रत्ययोपात्तत्वात्। इदानीं कर्तृकर्मसंख्याकालाः तैर्धयति वैयाकरणमतमनुसृत्य आख्यातार्थकारस्य धातर्थव्यापारे एव अन्वयः स्वीकर्तव्यः। यतो हि पचति गच्छति अभूत् एधते इत्यादौ कर्तृकर्मसंख्याकालाः प्रत्ययार्थाः। तत्र आख्यातार्थकारस्य धातुर्व्यापारे अन्वयः। यतो हि वर्तमाने लटु इत्यत्र धातोरित्यधिक्रियते। तच्च धातुपदं न स्वरूपपरं किन्तु अर्थपरमेव। अतः धातुपदं धात्वर्थपरं धात्वर्थस्तु परं व्यापारस्य। तयोर्मध्ये व्यापारस्य प्राधान्यात् धात्वर्थे इत्यस्य व्यापारे इत्यर्थः आयाति। अतः आख्यातार्थकारस्य धात्वर्थव्यापारे एव अन्वयः। यद्यपि समानप्रत्ययोपात्तत्वात् संख्यावत् कारस्यापि आख्यातार्थकर्तरि आख्यातार्थकर्मणि च अन्वयः इति वक्तुं युक्तो, परन्तु तथा सति अतीतभावनाके कर्तरि पाकानुकूलव्यापार अवगमनानन्तरमपि कर्तृवर्तमानत्वेन चैत्रस्तण्डुलं पचति इति प्रयोगापत्तिः। चैत्रस्तण्डुलं पचति अथवा चैत्रः तण्डुलौ अपाक्षीत् इति साधुप्रयोग अनापत्तिश्च। चैत्रस्तण्डुलं पचति इति सिद्ध्यति, परन्तु तत्तु न इष्टः, अइष्टञ्च आपद्यते। किञ्च चैत्रस्तण्डुलम् अपाक्षीदिति साधुप्रयोग अनापत्तिश्च। किञ्च पाक अनारम्भदशायां कर्तृसत्त्वे पचति इति प्रयोगापत्तिः। पच्यति इति भविष्यत्कारिकप्रयोग अनापत्तिश्च। अतः आख्यातार्थकारस्य
धातृर्धव्यापार एव अन्वयः न्याय्यः। यद्यपि फलमपि धातृर्थः न तत्र कालस्य अन्वयः, यतो हि फलस्य अनुत्पत्तिदशायां व्यापारसत्त्वे फलस्य असिद्धत्वात् तदा पचति इति प्रयोगः न सिद्ध्येत्। अपि तु पच्यति इति भविष्यत्कारकप्रयोग आपत्तिः, अतः कालस्य न फले अन्वयः वक्तव्यः। यद्यपि आख्यातार्थकालस्य धातुर्धव्यापारान्वये आमवादजडीकृतकलेवरे उत्थानानुकूलयत्नसत्त्वात्तु तत्र फलाभावेपि अयमुत्तिष्ठति इति प्रयोगापत्तिः। तत्र आमः नाम रोगविशेषः, तेन जडीकृतं कलेवरौ यस्य सः आमवादजडीकृतकलेवरः। उत्थानं नाम ऊर्ध्वदेशसंयोगः, तदनुकूलयत्नरूपव्यापारस्य विद्यमानत्वेन अयमुत्तिष्ठति इति प्रयोगापत्तिः। फले कालस्य अन्वयस्वीकारे तु फलस्य उत्थानस्य अनुत्पत्तेरिति न दोषः। तथापि आमवादजडीकृतकलेवरे उत्थानानुकूलव्यापारः वर्तते इति अन्यस्य पुरुषस्य ज्ञातुमशक्यत्वात् तदा अयमुत्तिष्ठति इति प्रयोगस्य अवकाशः एव नास्ति। यदि परकीययत्नस्य अप्रत्यक्षत्वेपि किञ्चित् चेष्टादिना अवगतौ तु तदा ज्ञानसम्भवात् अयमुत्तिष्ठति शक्त्यभावात् फलं तु न जायते इत्येवं प्रयोगः लोकप्रसिद्धः। वस्तुतः आमवादजडीकृतकलेवरीययत्नः न उत्थानानुकूलोऽपि न उत्थानानुकूलः, अपि तु तदुद्देश्यक एव। अतः अयमुत्तिष्ठति इति प्रयोगस्यैव असम्भवः। किन्तु यतते इत्येव प्रयोगस्तु साधुः। इदानीं प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायस्य विवरणं प्रस्तौमि। धात्वर्थतिङर्थयोर्मध्ये तिङर्थस्तु विशेषणम् इति तस्य विशेषणत्वम् उक्तम्। फलव्यापारयोर्धातुराश्रयेतु तिङस्पृताः फले व्यापारं प्रधानं तिङर्थस्तु विशेषणम् इत्युक्तम्। यद्यपि प्रकृतिप्रत्ययौ सहार्धं ब्रूतः तयोः प्रत्ययार्थस्य प्राधान्यम् इति मीमांसकोक्तन्यायमनुसृत्य तिङर्थस्यैव प्राधान्यं वक्तव्यं, न तु प्रकृत्यर्थस्य धात्वर्थस्य। तस्य न्यायस्य अयमर्थः। प्रकृतिप्रत्ययौ अर्धौ सहब्रूतः नाम एकोपस्थितिविषयीकुरुतः, न तु भेदेन। तत्र च प्रकृत्यर्थापेक्षया प्रत्ययार्थस्य प्रत्ययजन्यबोधविषयस्य प्राधान्यो विशेष्यतया प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्ययजन्योपस्थितिः हेतुरिति एतादृशव्युत्पत्तिसिद्धोऽयं कार्यकारणभावः फलति। अस्य प्राचीनन्यायस्य अनुवादक एव प्रकृतिप्रत्ययार्थयो प्रत्ययार्थस्य प्राधान्यमिति आधुनिकवचनं। तस्मात् तादृशन्यायमनुसृत्य तिङर्थस्यैव प्राधान्यं वक्तव्यं वैयाकरणैरपि। तथापि भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति निरुक्तकाराणां यास्कमहर्षिणां वचनमनुसृत्य तिङर्थापेक्षया धात्वर्थप्राधान्यमेव अध्यवसीयते।
तत्र भावप्रधानमिति आख्यातस्य लक्षणम्। आख्यायते सर्वप्रधानीभूतः अर्थः अनेन इति व्युत्पत्त्या आख्यातशब्दस्य धातुः इत्यर्थः न तु तिङ्प्रत्ययः। सत्त्वप्रधानानि नामानि इति नामलक्षणम्। नमन्ति आख्यातशब्दे गुणभावेन नमयन्ति वा स्वार्थं भावनां प्रति इति तदर्थः। अत एव गुणादयो बहुनि इति सूत्रव्याख्यानावसरे वैयाकरणशाकटायनस्य मतं नैरुक्तानां सिद्धान्तं च प्रतिपादयन् महाभाष्यकारः आह सर्वनामधातुजमाः निरुक्ते व्याकरणे शकटस्य च स्तोकम् इति। तस्मात् धातर्थस्यैव प्राधान्यं तिङर्थस्तु विशेषणमेव। अयमत्र सारांशः। फलव्यापारौ धातुवाच्यौ कर्तृकर्मसंख्याकालाः तिङ्प्रत्ययवाच्याः कर्तृप्रत्ययसमव्याहारे व्यापारस्य विशेष्यत्वं फलस्य विशेषणत्वं कर्मप्रत्ययसमव्याहारे फलस्य विशेष्यत्वं व्यापारस्य विशेषणत्वं फलव्यापारयोर्मध्ये व्यापारस्यैव प्राधान्यं धातुर्धतिङर्थयोः धातुर्धस्यैव प्राधान्यं न तु तिङर्थस्य। अतः प्रकृत्यर्थविशेष्यकबोधः तत्रापि व्यापारविशेष्यकबोधः। प्रकृतिप्रत्ययार्थयो प्रत्यार्थस्य प्राधान्यम् इति तु उत्सर्ग एव न सार्वत्रिकः। भावप्रधानवाक्यादिपति निरुक्तस्मृतिबलात् भूवादिसूत्रस्थभाष्यकारवचनाच्च तथा गुणादयो बहिर्मिति सूत्रस्थभाष्यकारवचनाच्च वैयाकरणानां प्रागुक्तः सिद्धान्तपक्षः नाम धातर्थस्यैव प्राधान्यमिति तत्तु न्याय्यमेव। इदानीं पश्चिमृगोधावती इत्यादि अनेक तिङन्तस्थलेषु बोधप्रकारः कथम् इत्येवं विचारः। चैत्रस्तण्डलं पचति इत्यादौ तिङ्प्रत्ययेन सामान्यरूपेण कर्ता बोध्यते। अनन्तरं निर्विशेषणसामान्यमिति न्यायेन स च कर्ता कः इति विशेषाकाङ्क्षायां स कर्ता चैत्र एव इति चैत्रपदनिर्देशेन बोध्यते। तथा च तिङर्थस्य कर्तुः प्रथमान्तेन चैत्रपदेन अभेदेन अन्वयः। यद्याख्यातार्थस्य धर्मिणः कर्त्रादेः प्रकृत्यर्थापेक्षया नाम धात्वर्थापेक्षया प्रधानत्वे प्रकृत्यर्थप्रकारकप्रत्ययार्थविशेषिकबोधोत्पत्तिः तर्हि भावप्रधानम् आख्यातम् इति स्मृतिविरोधः प्रसज्यते। अतः आख्यातार्थापेक्षया धात्वर्थस्यैव प्राधान्यम् अङ्गीकार्यम्। अतएव पश्चिमृगोधावती इत्यादि तिङन्तद्वयघटितवाक्ये फणिभाष्यसिद्धवाक्येकवाक्यता सिद्ध्यति। प्रकृत्यर्थमुख्यविशेष्यत्वात् एकमृगाभिन्नाश्रयिका या वर्तमाना धावनक्रिया तत्कर्मकं यदिष्टसाधनीभूतं दर्शनं तदनुकूला तत्कर्तृका क्रिया इत्येवं रीत्या पदैकवाक्यता सिद्ध्यति। प्रकृत्यर्थप्रकारकप्रत्यार्थविशेषकबोधस्वीकारे तु धावनक्रियाश्रिया भिन्नः मृगः दर्शनानुकूलक्रियाश्रिया भिन्नः त्वमिति बोधसिद्ध्या क्रिययोः परस्परम् अन्वय अलाभेन फणिभाष्यसम्मतपदैकवाक्यता न सिद्ध्यतीति आर्षवचनविरोधः दुर्वार एव।
किंच प्रथमान्तार्थमुखस्य धावनक्रियाविशेष्यत्वेन दृश्यक्रियायां कर्मत्वावत्तौ द्वितीयापत्तेश्च न हि पश्य इत्यत्र तमिति कर्म अत्याहार्यं तथा सति वाक्यभेदप्रसङ्गः उत्कटधावनक्रियाविशेषस्यैव दर्शनकर्मतया अन्वयस्य प्रतिपिपादयिषितत्वात्तु अध्याहारे अनन्वयापत्तिः दुर्वारा तथा स्वीकारे धावन्तं मृगं पश्य इत्येव प्रयुज्येत तस्मात् प्रकृत्यर्थस्य विशेषत्वमेव न्याय्यं तदैव पश्यमृगो धावति इति घटितवाक्यस्य परिभाष्यसम्मत्या क्रिययोः परस्परम् अन्वयस्य उपपत्तिः सिद्ध्यति अयञ्च अत्र विशेषः पश्यमृगो धावति इति भाष्यकारीय प्रयोगः किन्तु अपचतु ओदनं देवदत्तः पश्यति इति शत्रुविधायकसूत्रस्थ नाम लटशत्रुचारचाव प्रथमे समानाधिकरणे इति पाणिनिसूत्रस्थ पणिभाष्यप्रयोगमनुसृत्य जगद्गुरुणा भर्तृहरिणा महाभाष्यव्याख्याने वाक्यपदीये प्रयुक्तोऽयं प्रयोगः पश्यमृगो धावति इति किञ्च बहुष्वपि तिङन्तेषु साकाङ्क्षेषु एकवाक्यता इति हरिवचनाच्च तिङन्तद्वयघटितवाक्यम् एवं तिङन्तत्रयघटितवाक्यमपि साध्वेव अस्मिन् पाठे फलव्यापारयोरुभयोरपि विशेषणत्वं विशेष्यत्वं च कर्तृकर्मसंख्याकालानां तिङर्थत्वम् एवम् आख्यातार्थविषये नैयायिकानाम् आशयः आख्यातार्थकारस्य धातुर्व्यापारे अन्वयः इति वैयाकरणमतम् प्रकृतिप्रत्ययार्थयो प्रत्ययार्थस्य प्राधान्यमिति मीमांसकोक्तस्य न्यायस्य विवरणं तस्य औत्सर्गिकत्वञ्च एवमेव पश्यमृगो धावति इति अनेकतिगन्तघटितस्थलेषु बोधप्रकारः तत्र महाभाष्यकारस्य वचनप्रामाण्यं वाक्यपदीयकारस्य भर्तृहरेः सम्मतिश्च एते विषयाः अत्र इदानीं विचारिताः।